द्वादशस्कन्धः अथ नवमोऽध्यायः फ्रम् श्लोक 1 सूत उवाच सूत उवाच संस्तुतो भगवानित्थम् मार्कण्डेयेन धीमता संस्तुतो भगवानित्थम् मार्कण्डेयेन धीमता संस्तुतो भगवानित्थम् मार्कण्डेयेन धीमता नारायणो नरसखा प्रीत आह भृगूद्वहम् नारायणो नरसखा पीताः गुरुवहम् नारायणो नरसखा पीताः गुरुवहम् सूतोवाच संस्तुतो भगवानित्थम् मार्कण्डेयो धीमता नारायणो नरसखा पीताः गुरुवहम् श्रीभगवानुवाच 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 भो भो ब्रह्मर्षिवर्यासि सिद्ध आत्मसमाधिना ब्रह्मर्षिवर्यासिद्धात्मसमाधिना ब्रह्मर्षिवर्यासिद्धात्मसमाधिना मयि भक्त्या न पायिन्या तपस्वाध्याय संयमैः मयि भक्त्या तपस्वाध्याय संयमैः मयि भक्त्या तपस्वाध्याय संयमैः श्रीभगवानुवाच भो भो ब्रह्मर्षिवर्यासिद्धात्मसमाधिना मयि भक्त्या तपस्वाध्याय संयमैः वयं ते परितुष्टास्म त्वद्बृहद्व्रतचर्यया वयं ते परितुष्टास्मद्बृहद्व्रतचर्यया वयं ते परितुष्टास्मद्बृहद्व्रतचर्यया वरं प्रतीच भद्रं ते वरदेशात् अभीप्सितम् परं प्रतीच भद्रं ते वरदेशादभीप्सितम् परं प्रतीच भद्रं ते वरदेशादभीप्सितम् वयं ते परितुष्टास्मद्बृहद्व्रतचर्यया परं प्रतीच भद्रं ते वरदेशादभीप्सितम् ऋषिरुवाच ऋषिरुवाच चितं ते देवदेवेश प्रपन्नार्तिहराचित वन्दे देवदेवेश प्रपन्नार्तिहराच्युत वन्दे देवदेवेश प्रपन्नार्तिहराच्युत परेणैतावतालं नो यद्भवान् समदृश्यत परेणैतावतालं नो यद्भवान् समदृश्यत ऋषिरुवाच श्रीमन्ते देवदेवेश प्रपन्नार्तिहराच्युत भवान् समदृश्यत गृहीत्वा जादयो यस्य श्रीमत्पादाब्जदर्शनम् गृहीत्वा जालयो यस्य श्रीमत्पादाब्जदर्शनम् गृहीत्वा जालयो यस्य श्रीमत्पादाब्जदर्शनम् मनसा योगपक्वेन स भवान् मेक्षगोचरः मनसा योगपक्वेन स भवान् मेक्षगोचरः मनसा योगपक्वेन स भवान् मेक्षगोचरः गृहीत्वा जालयो यस्य श्रीमत्पादाब्जदर्शनम् मनसा योगपक्वेन स भवान् मेक्षगोचरः अताप्यम्बुजपत्राक्ष पुण्यश्लोकशिखामणि अदाप्यम्बुजपत्राक्ष पुण्यश्लोकशिखामणे अदाप्यम्बुजपत्राक्ष पुण्यश्लोकशिखामणे द्रक्ष्ये मायां ययालोकः सपालो वेद सद्भिदान् द्रक्ष्ये मायां ययालोकः सपालो वेद सद्भिदान् द्रक्ष्ये मायां ययालोकः सपालो वेद सद्भिदान्
पीडितोर्चितः कामं ऋषिणा भगवान् मुने पीडितोऽच्युतः कामं ऋषिणा भगवान् मे पीडितोऽच्युतः कामं ऋषिणा भगवान् मे तथेति स स्वयं प्रागात् बदर्याश्रमम् ईश्वरः तमेव चिन्तयन्नर्थं ऋषि स्वाश्रम एव सः वसन्नग्न्यर्कसोमाम्बूभुवायुर्यदात्मनो ध्यायन् सर्वत्र च हरिं भावद्रव्येण पूजयत् ध्यायन् सर्वत्र च हरिं भावद्रव्येण पूजयत् ध्यायन् सर्वत्र च हरिं भावद्रव्येण पूजयत् क्वचित् पूजा वितस्मार प्रेम प्रसर संप्लुतः तस्यैकदा भृगुश्रेष्ठ पुष्पभद्रा तटे मुनेः तस्यैकदा भृगुश्रेष्ठ पुष्पभद्रा तटे मुनेः तस्यैकदा भृगुश्रेष्ठ पुष्पभद्रा तटे मुनेः उपासीनस्य संध्यायां ब्रह्मन् वायुरभून्महान् उपासीनस्य संध्यायां ब्रह्मन् वायुरभून्महान् उपासीनस्य संध्यायां ब्रह्मन् वायुरभून्महान् तस्यैकदा भृगुश्रेष्ठ पुष्पभद्रा तटे मुनेः उपासीनस्य संध्यायां ब्रह्मन् वायुरभून्महान् तं चण्डशब्दं समुदीरयन्तम् चण्डशब्दं समुदीरयन्तम् चण्डशब्दं समुदीरयन्तम् बलाहक अन्वभवन् करालाः बलाहका अन्वभवन्तरालाः बलाहका अन्वभवन्तरालाः अक्षस्तविष्टा मुमुचुः तटिद्भिः त्वनन्त उच्चैरभिवर्षधाराः ततो व्यदृश्यन्त चतुस्समुद्राः तमन्तदक्ष्मातलमाग्रसन्तः
समीरवेगोर्निरुग्रनक्रमः भयावर्तगभीरघोषाः अन्तर्बहिश्चाभिरदित्युविखरैः शतहृदाभिरुपदापितं जगत् चतुर्विधं वीक्ष्य सहात्मना मुनिः जलाप्लुतां स्वां विमना समत्रसत् तस्यैवमुद्वीक्षत उर्मिभीषणः प्रभञ्जनागूर्णितवर्महार्णः आपूर्यमानो वरषद्भिरम्बुदैः श्वामप्यदाद्वीपवर्षाद्रिभिः समम् तक्ष्मान्तरिक्षं सदिवं सभागणम् त्रैलोक्यमासीत् सह दिग्भिराप्लुतम् स एक एवोर्वरितो महामुनिः बभ्राम विक्षिप्य जटाजडान्वत् क्षुतत्परीतो मकरैस्तिमिङ्गिलैः उपद्रुतो वीचिनभस्पता हतः तमस्य पारे पतितो भ्रमन्दिशो न वेदखं गांच परिश्रमेशितः
क्वचित् गतो महावर्ते तरलैस्ताडितः क्वचित् यादोभिर्भक्ष्यते क्वापि स्वयमन्योन्यघातिभिः क्वचित् शोकं क्वचिन् मोहं क्वचित् दुःखं सुखं भयम् क्वचित् शोकं क्वचित् मोहं क्वचित् दुःखं सुखं भयम् क्वचित् शोकं क्वचित् मोहं क्वचित् दुःखं सुखं भयम् क्वचिन् मृत्युम् अवाप्नोति व्याध्यादिविरुदार्दितः क्वचित् मृत्युम् अवाप्नोति व्याध्यादिविरुदार्दितः क्वचित् मृत्युम् अवाप्नोति व्याध्यादिविरुदार्दितः क्वचित् शोकं क्वचित् मोहं क्वचित् दुःखं सुखं भवेत् क्वचित् मृत्युम् अवाप्नोति व्याध्यादिविरुदार्दितः आयुतायुतवर्षाणां सहस्राणि शतानि च यतेयुर्भ्रमतस्तस्मिन् विष्णुमायावृतात्मनः स कदाचित् भ्रमन्तस्मिन् पृथिव्या ककुदिद्विजः न्यग्रोधपोतं ददृशे फलपल्लवशोभितम् श्री हरये नमः। श्री हरे